धृताशीलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकध्रुव सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेजो वृषो द्विविधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशो मृतोपः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिश्चत्रुतापनः न्यग्रोधो दुम्बरोश्वस्तश्चानूराग्निशूधनः सहस्रार्ची सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नभो चिन्त्यो भयकृद्भयनाशनः अनुरुग्रः कृशस्तूलो गुणगुणनिर्गुणो महान् अकृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारवृत्तदितो योगी योगीशः सर्वकामदः आश्रम